श्रीऋणमोचन महागणपतिस्तोत्र ओम अस्य श्रीऋणमोचन महागणपतिस्तोत्रस्य शुक्राचार्य ऋषि अनुष्टुप छंदः श्रीऋणमोचक महागणपतिर्देवता मम ऋणमोचन महागणपति प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ ध्यान। रक्तांगं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणेव ऋणमुक्तो भविष्यति। अथ ध्यान। रक्तांगं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये
धूम्रांबरम धूम्रवर्णम धूम्रगंधानुलेपनम होम धूम प्रियम देवम नमामि ऋणमुक्तये भालनेत्रम भालचंद्रम पाशांकुशधरम विभुम चामरालंकृतम देवम नमामि ऋणमुक्तये इदं त्वणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। अथ ध्यानम्। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशांकुशेष्टा भयधरमतुलं चंद्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्रांबरं धूम्रवर्णं धूम्रगन्धानुलेपनं होम धूम प्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचंद्रं पाशांकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये इदं त्वणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। अथ ध्यानम्। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशांकुशेष्टा भयधरमतुलं चंद्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये
पीतांबरम पीतवर्णम पीतगंधानुलेपनम पीतपुष्प प्रियम देवम नमामि ऋणमुक्तये धूम्रांबरम धूम्रवर्णम धूम्रगंधानुलेपनम होम धूम प्रियम देवम नमामि ऋणमुक्तये भालनेत्रं भालचंद्रं पाशांकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये इदं त्वणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। अथ ध्यानम्। रक्तांगं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशांकुशेष्टा भयधरमतुलं चंद्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्रांबरं धूम्रवर्णं धूम्रगंधानुलेपनं होम धूम प्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचंद्रं पाशांकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये इदं त्वणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। अथ ध्यानम्। रक्तांगं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशांकुशेष्टा भयधरमतुलं चंद्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्त
रक्ताम्बरम रक्तवर्णम रक्तगंधानुलेपनम रक्तपुष्प प्रियम देवम नमामि ऋणमुक्तये पीतांबरम पीतवर्णम पीतगंधानुलेपनम पीतपुष्प प्रियम देवम नमामि ऋणमुक्तये धूम्रांबरम धूम्रवर्णम धूम्रगंधानुलेपनम होम धूम प्रियम देवम नमामि ऋणमुक्तये भालनेत्रं भालचंद्रं पाशांकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये इदं त्वणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। अथ ध्यानम्। रक्तांगं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगंधेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशांकुशेष्टा भयधरमतुलं चंद्रमौलिं त्रिनेत्रं ध्यायेत् शांत्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगंधानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगंधानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीतांबरं पीतवर्णं पीतगंधानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्रांबरं धूम्रवर्णं धूम्रगंधानुलेपनं होम धूम प्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचंद्रं पाशांकुशधरं विभुं चामरालंकृतं देवं नमामि ऋणमुक्तये इदं त्वणहरं स्तोत्रं संध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति। अथ ध्यानम्। रक्तांगं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगंधेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशांकुशेष्टा भयधरमतुलं चंद्रमौलिं त्रिनेत्रं ध्यायेत् शांत्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये
कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणेव ऋणमुक्तो भविष्यति। अथ ध्यान। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तमेकं ब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शम्भोः नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणेव ऋणमुक्तो भविष्यति। अथ ध्यान। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये एकाक्षरं ह्येकदन्तमेकं ब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये
महागणपतिं देवं महासत्वं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणेव ऋणमुक्तो भविष्यति। अथ ध्यानम्। रक्ताङ्गं रक्तवस्त्रं सितकुसुमगणेः पूजितं रक्तगन्धेः क्षीराब्धौ रत्नपीठे सुरतरुविमले रत्नसिंहासनस्थं दोर्भिः पाशाङ्कुशेष्टा भयधरमतुलं चन्द्रमौलिं त्रिनेत्रं ध्यायेत् शान्त्यर्थमीशं गणपतिममलं श्रीसमेतं प्रसन्नं। स्मरामि देवदेवेशं वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धुं नमामि ऋणमुक्तये। एकाक्षरं ह्येकदन्तं मेकं ब्रह्मसनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं शंभो नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णसर्वोपवीतं च नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पप्रियं देवं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पप्रियं देवं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं होमधूमप्रियं देवं नमामि ऋणमुक्तये। भालनेत्रं भालचन्द्रं पाशाङ्कुशधरं विभुं चामरालङ्कृतं देवं नमामि ऋणमुक्तये। इदं तृणहरं स्तोत्रं सन्ध्यायां यः पठेन्नरः षण्मासाभ्यन्तरेणेव ऋणमुक्तो भविष्यति।